श्रीसरस्वतीस्तोत्रम्। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। आशासुराशि भवदङ्गवल्ली वासैव दासीकृतदुग्धसिन्धुं मन्दस्मितैर्निन्दितशारदेन्दुं वन्देरविन्दासनसुन्दरी त्वां। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सरस्वतीं च तां नौमि वागधिष्ठा त्रिदेवतां देवत्वं प्रतिपद्यन्ते यदनुग्रहतो जनाः। पातु नो निकषग्रावा मतिहेम्न सरस्वती प्राज्ञेतरपरिच्छेदं वचसैव करोति या। शुक्लां ब्रह्मविचारसारपरमां माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां च ददतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशिनि विरञ्चि हरीश वन्दे। कीर्तिप्रदेऽखिलमनोरथदे महार्हे विद्याप्रदायिनि सरस्वती नौमि नित्यम्। श्वेताब्जपूर्णविमलासनसंस्थितेः श्वेताम्बरावृतमनोहरमञ्जुगात्रे उद्यन्मनोज्ञ शीतपङ्कजमञ्जुलासे विद्याप्रदायिनि सरस्वती नौमि नित्यम्। मातस्त्वदीय पदपङ्कज भक्तियुक्ता ये त्वां भजन्ति निखिलान्नपरान् विहाय ते निर्जरत्वमिह यान्ति कलेवरेण भुवन्निवायुगगनाम्बुविनिर्मितेन। मोहान्धकारभरिते हृदये मदीये मातः सदैव कुरु वासमुदारभावे। सूयाखिलावयवनिर्मलसुप्रभावी शीघ्रं विनाशय मनोगतमन्धकारम्। ब्रह्मा जगत् सृजति पालयतीन्दिरेश शम्भुर्विनाशयति देवि तव प्रभावे। न स्यात् कृपा यदि तव प्रकटप्रभावे न स्युः कथञ्चिदपि ते निजकार्यदक्ष। न शिर्मेधाधरागपुष्टिगौरीपुष्टिप्रभाधृते एताभिपायितनुभिरष्टाभिर्मा सरस्वती। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदवेदान्तवेदाङ्ग विद्यास्थानेभ्य एव च। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षि विद्यां देहि नमस्तु ते। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी।